वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरं समाश्रित्य यत् दशमं पत्रं प्रवर्तते तत्र स्त्रीप्रत्यय प्रकरणे टिड्ढाणी इत्यादि सूत्रार्थविचारः इत्यंशम् आश्रित्य पाठः प्रचलिष्यति। पाठस्य मुख्याः अंशाः एते भवन्ति यथा प्रस्तावना, उपोद्घातः, यासुटो ङिद्वचनस्य ज्ञापकत्व निराकरणं, पिच्च ङिन्न ङिच्च पिन्न इत्यत्र भाष्य प्रामाण्यं, वार्तिककारमत निराकरणं, सूत्रे मात्रच् इति प्रत्याहारः इति निरूपणम्, आक्षिकी इत्यादौ प्रक्रिया विचारः, अन्ते पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे प्रामुख्यं वहन्ति। अतीते पाठे टिड्ढाणि द्वयसच दग्धने मात्रच तयपुट्ठकुठैकै क्वरपः इति सूत्रार्थविचारः कृतः। तत्र सूत्रस्य लघुव्याख्यानं, सूत्रोदाहरणप्रक्रिया विचारः, ततः ताच्छीलिकेर्णि अण्कृतानि भवन्ति इति परिभाषायाः प्रस्तावना, तस्याः परिभाषायाः समाश्रयणेन चौरी इत्यादिरूपसिद्धिः, ततः परं नैस्नै ईकख्युंस्तरणतलणानौपसङ्ख्यानम् इति वार्तिकस्य विचारः, तत्र उदाहरणप्रदर्शनं, ततः लाश्रयम् अनुबन्धकार्यन्नादेशानाम् इति नियमसिद्धिप्रकारः, एवं क्वचिद् अनुबन्धकार्ये प्यदल् विधिनिषेधः प्रवर्तते इति विचारः, अन्ते पाठस्य सारः इत्येतान् अंशान् समाश्रित्य अतीतः पाठः समाप्तः। सम्प्रति अस्मिन् पाठे यासुटो ङिद्वचनस्य ज्ञापकत्व निराकरणं नाम सिद्धान्तकौमुद्यां यासुटो ङिद्वचनेन लाश्रयम् अनुबन्धकार्यं नादेशानाम् इति नियमः ज्ञाप्यते इति दीक्षितमहाशयैः उक्तं, किन्तु तत् निराक्रियते अद्यतने पाठे श्रीमन्नागेशोपाध्यायैः। कथं निराक्रियते इत्यत्र अत्र पिच्च ङिन्न ङिच्च पिन्न इति भाष्यवचनप्रामाण्यं प्रदर्शितम्। एवं निरनुबन्धकग्रहेण रसानुबन्धकस्य इति परिभाषायाः विचारः, तस्याः परिभाषायाः अत्र न प्रवृत्तिः। एवं अस्मिन् सूत्रे मात्रच् इत्युक्ते प्रमाणे द्वयसच दग्धने मात्रचः इति सूत्रविहितः मात्रजिति न, किन्तु केवलं मात्रच् प्रत्ययः इत्येव न, किन्तु मात्रजित अयं प्रत्याहारः इति निरूपणम्, अन्ते पाठस्य सारः इत्येतान् अंशान् समाश्रित्य पाठः प्रचलिष्यति। परेतु यासुटो ङित्वं न ज्ञापकम् पिदर्थं ङित्वम् इति भाष्यात् सार्वधातुकमपि इति सूत्रे अपिदित्यावर्त्य प्रसज्य प्रतिषेधसिद्धेन ङिच्च पिन्न पिच्च ङिन्न इत्यनेन हलश्नशानज्झौ इति सूत्रभाष्योक्तेन पित्सु ङित्व अप्रसक्तेः शानचः शित्वमपि तत्सूत्रे एव भाष्ये प्रत्याख्यातम्। हेरपित्वस्य तादगो ङित्वस्य वैयर्थ्यापत्तिश्च ज्ञापकत्वे दूषणमप्युक्तं भाष्ये, तस्मात् वक्ष्यमाणा इत्यादौ सत्यभिधाने अजादिपाठात् टाप् इति शेखरस्थाः पङ्क्तयः। वस्तुतः लाश्रयम् अनुबन्धकार्यं नादेशानाम् इति नियमः किमर्थं स्वीकर्तव्यः जातः इति चेत्, वक्ष्यमाणा इत्यत्र टिड्ढाणि इत्यादिना सूत्रेण प्राप्तस्य ङीपो वारणाय अयं नियमः स्वीकृतः, किन्तु यासुटो ङित्वेन लाश्रयम् अनुबन्धकार्यं नादेशानाम् इति ज्ञाप्यते इत्युक्तम्। एतावता वच् धातुः लृट् लकारः लृटः स्थाने लृटसद्वा इति सूत्रेण शानच् आदेशः भवति वच्
आन स्यतासीलुटो इति सूत्रेण स्या विकरणः वच स्या आन चोः कुः इति सूत्रेण चकारस्य गुत्वं वक् स्या तत्र आदेशप्रत्ययसूत्रेण सकारस्थाने षत्वे वकुष्य कषयोर्विवेक्ष्य वक्ष्य आन इति स्थिते आनेमुक् इति सूत्रेण अदन्तस्याङ्गस्य मुक् आगमः स्यात् आने परे मुगागमे कृते वक्ष्यम् आन वक्ष्यमाण अट्कुप् इत्यादिना सूत्रेणत्वे कृते वक्ष्यमाण इति रूपम्। अत्र वस्तुतः लृटः स्थाने शानच् आदेशः इति हेतोः स्थानिवद्भावेन लृटि विद्यमानं टित्वमादाय अत्रापि टिड्ढाण इत्यादिना सूत्रेण ङी प्राप्तः। किन्तु अयं ङी कथं वारितः इत्युक्ते यासुटो ङिद्वचनेन लाश्रयम् अनुबन्धकारिण आदेशानामिति ज्ञापनात्। कथम् इत्युक्ते अत्र किञ्चित् प्रक्रिया पूर्वमुक्तैव पुनरपि कदाचित् वक्तव्यमेव अस्ति। भूयात् इति रूपं पश्यामः। भू सत्तायाम् इति धातुः आशिष लिङ्लोटौ इति सूत्रेण आशीर्वचने अर्थे लिङ् लकारः तत्र लिङ्गः स्थाने तिप्तस्य इत्यनेन सूत्रेण तिपादेशे पकारसम्बन्धलोपे भूति इतस्य इति सूत्रेण इकारसलोपे भूत् यासुड् परस्मैपदेषु उदात्तो सूत्रेण यासुडागमः भूयास् त् सुड्तिथोः इति सूत्रेण सुडागमश्च भूयास् स् त् स्को संयोगाद्योर् सूत्रेण सकारद्वयस्यापि निवृत्तिः भूयात्। अत्र वस्तुतः लिङ् लकारः ङिदस्ति तस्य स्थाने आदेशः तिप् आगतः स्थानिवद्भावेन तिपि अपि ङित्वम् अस्ति तेन किङिति च इति निषेधात् भू इत्यत्र ऊकारस्य स्थाने सार्वधातुकार्धसूत्रेण यः गुणः प्राप्तः सः निषेधयितुं शक्यते। एवं स्थिते भगवता पाणिनिना यासुट् इति आगमस्य ङित्वम् उक्तम्। इदं ङित्वं किमर्थम् इति चेत् किङिति चेत् निषेधस्य प्रवृत्त्यर्थं। वस्तुतः यासुटः ङिद्वचनस्य आवश्यकता नास्ति। कुतः इत्युक्ते लकारस्य लिङः स्थाने आदेशः यः तिप् वर्तते सोऽपि स्थानिवद्भावेन ङित् भवति इति हेतोः यच्च तिपः ङित्वेनैव तत्र गुणनिषेधसम्भवे पुनः अत्र यासुट् आगमस्य ङित्वं व्यर्थं तद्व्यर्थं सत् लाश्रयम् अनुबन्धकारिण आदेशानामिति ज्ञापयति। तेन शानचि लाश्रयम् इत्युक्ते लकारनिमित्तकम् इत्यर्थः। शानचि टित्वं कथमतिदिश्यते इत्युक्ते स्थानिनि लृट् लकारे लृङ् लकारे अस्ति इत्यादाय। किन्तु इदानीम् अनेन यासुटः ङिद्वचनेन लाश्रयम् अनुबन्धकारिण आदेशानामिति ज्ञापनात् आदेशे शानचि लाश्रयं कार्यं नाम तत्र ङित्वं नातिदिश्यते। यदा नातिदिश्यते तर्हि तत्र एवं शानच्यपि यदा नातिदिश्यते तर्हि अत्र ङित्वनिमित्तकः ङी प्रत्ययः न प्रवर्तते इति दीक्षितमहाशयानाम् आशयः। नागेशोपाध्यायानां सिद्धान्ते तु इदं ज्ञापकत्वं न घटते। कुतः? भाष्यविरोधात्। कथम् इत्युक्ते यासुड्विधायकसूत्रे भाष्ये नाम यासुड् परस्मैपदेषु उदात्तो ङिच् सूत्रे भाष्ये किमर्थं यासुटो ङित्वमुच्यते इति शङ्का कृता। नाम यासुडागमस्य ङित्वं किमर्थम् इति चेत् यासुटो ङिद्वचनं पिदर्थं पिति वचनानि प्रयोजयन्ति इति भाष्यं। नाम पिति तिबादौ लादेशे प्राप्तानि सार्वधातुकार्धधातुकयोः इत्यादीनि यासुटः ङित्वं प्रयोजयन्ति इत्यर्थः। नाम सार्वधातुकार्धादिकसूत्रेण गुणो वा नो चेत् या काचित् वृद्धिर्वा या प्राप्ता तन्निषेधार्थमत्र ङिद्वचनं किञ्चित् निषेधस्य प्रवृत्त्यर्थम् इदं भवति इत्युक्तम्। अतः लाश्रयम् अनुबन्धकारिणादेशानामिति ज्ञापनं भाष्यविरुद्धं। कुतः इत्युक्ते तत्र प्रयोजनमुक्तं। ज्ञापकत्वं कदा भवति?
वैयर्थमस्ति चेत् तदानीं व्यर्थं सत् ज्ञापयति किन्तु सार्वधातुकार्धातुकयोः इत्यादीनि यासुडः ङिद्वचनं प्रयोजयन्ति इति भाष्ये उक्तम् अत एव यौति इति रूपम् अत्र कथं यु मिश्रणे अमिश्रणे च इति धातुः वर्तमाने लट् प्रथम पुरुष एकवचने तिबादेश पकार संबंधलोपे यु ति कर्तरि शपु अधि प्रभृतिभ्यः शपः शपः लुकु यु ति इदानीम् उतो वृद्धिर्लुकि हलि इति सूत्रेण तत्र उकारस्य ऊर्ध्वौ औकारे यौति इति रूपम् नाम इयं वृद्धिः युयात् इत्यत्रापि प्राप्नोति लिङ्लकारे कथं यु पूर्वोक्तरीत्या यु लिङ्लकारः किन्तु अत्र तु विधिलिङ्लकारः यु लिङ् यु ति इतश्चैकारलोपः यासोडागमः यु या त् पूर्वोक्तया रीत्या सुडितिथो सूत्रेण सुडागमः यासुडु उभयत्रापि द्वयोरपि सकारयोः स्को संयोगसूत्रेण लोपे यु यात् अत्रापि उतो वृद्धिर्लुकहलि इति सूत्रेण तत्र वृद्धिः प्राप्ता किन्तु यासुडः ङिद्वचनात् वृद्धिः न प्रवर्तते इत्येवं रीत्या अस्य यासुडो ङित्वस्य सार्थक्यं वर्तते इति तिपः पित्वेपि तिप् पित् वस्तुतः किन्तु लिङ् इति यः ङित् लकारः तस्य स्थाने विहितत्वात् न पित् इति हेतोः नाम आदेशः भवति तिप् पित् स्थाने भवति लिङ् ङित् अतः तिपः पित्वेपि लिङ्गः ङितः स्थाने विहितत्वात् न पित् नाम अयम् आदेशः पित् भवतु नाम स तु पित् न भवति इति हेतोः अत्र गुणः वृद्धिर्वा न प्रवर्तते अत एव उतो वृद्धिरिति नाम उतो वृद्धिर्लुकहरि इति सूत्रे कौमुद्यां युयात् उतो वृद्धिर्न भाष्ये पिच्च ङिन्न ङिच्च पिन्न इति व्याख्यानात् विशेषविहितेन ङित्वेन पित्तस्य बाधात् इति कौमुद्यां स्पष्टमुक्तम् अतः इदं ज्ञापकत्वं न घटते एव तदनन्तरं हलश्न शानज्झौ इति सूत्रभाष्यम् अत्र प्रमाणम् तत्र हि किमर्थः शकारः इति तस्य प्रश्नः इत्युक्ते श्ना इति विकरणस्य स्थाने शानच् आदेशः कृते नाम हलन्ताद् धातोः परस्य श्ना इति विकरणस्य शानच् आदेशः भवति हौ नाम हि प्रत्यये परे लोट् मध्यमपुरुष एकवचने तत्र भाष्ये एवं शङ्का कृता किमर्थः शकारः श्ना विकरणस्य शित्करणानर्थक्यं स्थानिवत्वात् शितोऽयमादेशः नाम यदा तत्र शानच् इति विधीयते कस्य स्थाने विधीयते श्ना इत्यस्य स्थाने अतः तस्यैव श्ना इत्यस्यैव शित्कं वर्तते हेतोः आनर्थक्यं कस्य आनर्थक्यं शानजः शित्वस्य आनर्थक्यं पंक्तिं जाग्रतया पश्यन्तु श्नाविकरणस्य शित्करणात् एतत् किं जातं श्ना स्वतः शित् भवति इति हेतोः आनर्थक्यं कस्य आनर्थक्यं पुनः शानजः शित्वस्य आनर्थक्यं कुतः स्थानिवत्वात् विवरणं दीयते भाष्ये एव शितः अयमादेशः नाम श्ना इत्यस्य स्थानिवद्भावात् शानजपि शित् भविष्यति एतावता शित्करणं किमर्थम् इति प्रष्टुः आशयः तदानीम् एवं वक्ष्यामि सार्वधातुकं ङित् भवति पिन्ना सार्वधातुकप्रत्ययः यः ङित् सः ङिदेव भवति न कदाचित् पिन्ना एवं तावत् पितः ङित्वं प्रतिषिद्धम् अतः लिङ् नाम ङित् लिङ् वा भवतु लुङ् वा भवतु लृङ् वा भवतु ङित् यः यः भवति तस्य स्थाने यः यः पिदागतः सः कदापि पिन्न भवति पिच्चङिन्ना ङिच्च पिन्न एवं तावत् पितः ङित्वं प्रतिषिद्धम् ततः असंयोगाल्लिट् भवति ङिच्च पिन्न भवति असंयोगाल्लिट् कित् भवति किन्तु यः यथा ङित् पिदपि न भवति एवं ङितः पित्वं प्रतिषिद्धम् अत्र कैयटः महाशयः वर्णयति असंयोगादिति नाम असंयोगाल्लिट् इति प्रतीकमादाय तैः उक्तम् अत्र ङित् अबिदिति वर्तते तेन
ङित् भवन् पिन् न भवति पिन्न इति तातगः पित्वं निषिध्यते इति स्पष्टं तत्र उक्तम्। अनेन किं ज्ञायते शानजः शित्वं व्यर्थं सत् ङिच्च पिन्न पिच्चगिन्न इति अंशं ज्ञापयति। अनन्तरं सार्वधातुकमपि सूत्रे भाष्येपि अयं सिद्धान्तः वर्तते। एतावता यासुड् परस्मैपदेषु उदात्तो ङिच्च इति सूत्रस्थं भाष्यम् अस्माभिः परिशीलितम्। एवं हलश्नशानद्विसूत्रस्थं भाष्यं परिशीलितम्। एवं सार्वधातुकसूत्रे भाष्येपि अयं सिद्धान्तः वर्तते। तत्र हि किं पुनरयं पर्युदासः यदन्यत् पितः इति नाम सार्वधातुकम् अपित् इति वर्तते। अपित् इत्यत्र किम् अयं पर्युदासो वा प्रसज्य प्रतिषेधो वा इति, नाम पित् भिन्नम् इति वा नो चेत् सार्वधातुकं पित् न भवति, नाम पुनरपि श्रूयताम्, अपित् नाम पित् भिन्नं यत् तत् सार्वधातुकं भवति इति वा, नो चेत् अपित् नाम पित् सार्वधातुकं न भवति इति वा इति। पुनः पश्यन्तु, किं पुनरयं पर्युदासः यदन्यत् पितः इति आहोस्वित् प्रसज्य प्रतिषेधः पिन्न इति। अपिन् ङित् इति चेत् नाम पर्युदासपक्षे शबेकादेशे प्रतिषेधो वक्तव्यः। च्यवन्ते प्लवन्ते किं कारणम् आदिवत्वात्। पिदपितोः एकादेशः अपितः आदिवत् स्यात्। अस्ति अन्यत् पितः इति कृत्वा ङित्वं प्राप्नोति। अतः अत्र ङित्वं प्राप्नोति इति हेतोः पर्युदासे अयं दोषः। अस्तु तर्हि प्रसज्य प्रतिषेधः पिन्न इति। अत्र उद्योतव्याख्यायां हलश्नशानज्झौ इति सूत्रे ङिच्च पिन्न पिच्चगिन्न इत्येतत् सिद्ध्यर्थं प्रसज्य प्रतिषेध एव आश्रितः। एतावता भाष्यस्य परिशीलनेन कः अर्थः ज्ञायते इत्युक्ते नात्र पर्युदासः किन्तु प्रसज्य प्रतिषेधः इति। अतः वक्ष्यमाणा इत्यत्र दीक्षितोक्तरीत्या ङीप् वारणं कर्तुं न शक्यते। ङीप् वारणं नैव भवति। अत्र प्रश्नः, भोः सूत्रकाराणां मते ङीप् प्राप्नोति, यतोहि ङिच्च पिन्न पिच्चगिन्न एतत् सर्वं भाष्यकाराणां सिद्धान्तः। सूत्रकाररीत्या तु लृट् लकारः सः टित् भवति, तस्य स्थाने अयं तत्र शानजादेशः आगतः इत्युक्ते सोऽपि स्थानद्भावेन टित् भवति इति हेतोः ङीप् प्राप्नोत्येव इति पुनः प्रश्नः आगतः। समाधानोच्यते अनल्विधौ इति तातङि पित्व अनतिदेशे सार्वधातुक इत्येव ङित्वस्य सिद्धतया हेरपित्वस्य तातङो ङित्वस्य वैयर्थ्यं स्यात्। कथम् इत्युक्ते अनल्विधौ इति नाम तुह्योस्तातङ् आशिष्यन्यतरस्याम् इति सूत्रं। तु स्थाने हि स्थाने च तातङादेशः विहितः। तातङि पित्व अनतिदेशे नाम तिप् प्रत्यये विद्यमानं पित्वम् अथवा सिप् प्रत्यये विद्यमानं पित्वं वा अत्र तातङि नातिदिश्यते। अनतिदेशे सार्वधातुक इत्येव ङित्वस्य सिद्धतया, नाम अत्र अपिदित्यस्य हैरपित्वं व्यर्थम्। एवं तातङः ङित्वस्य वैयर्थ्यं स्यात्। यतोहि तातङः ङित्वं किमर्थम् इति चेत् कदाचित् स्थानिवद्भावेन पित्वं स्यात्। यतोहि तिप् पित् भवति इत्युक्ते स्थानिवद्भावेन पित् स्यात् इति न। कुतः इत्युक्ते अयं तिप् कस्य स्थाने आगतः इत्युक्ते लोटः स्थाने आगतः इति हेतोः। अत एव शेखरकारैः तस्माद् वक्ष्यमाणा इत्यादौ सत्यविधाने अजादिपाठात् टाप् इति। एतावता हलश्नशानझौ नाम श्न्यः शानचः शित्वेन क्वचित् अनुबन्धकार्येऽप्यनल्विधनिषेधज्ञापनाद्वा तत्र वक्ष्यमाणा इत्यत्र ङीप् वारितः। किन्तु शेखरकाराः वदन्ति वक्ष्यमाणा इत्यत्र वस्तुतः ङीपः वारणं भवितुं नार्हति। यदि कदाचित्
वक्ष्यमाणशब्दस्य स्त्रीलिङ्गे प्रयोगः अस्ति चेत् शिष्टानां प्रयोगः अस्ति चेत् अजादिपाठे नाम आकृतिगणः अतः अजादिष्टापितसूत्रेण अजादिगणस्य आकृतिगणत्वम् आश्रित्य टा प्रत्ययः कर्तव्यः न तत्र ङीपः सम्भयः नास्ति इति। अत्र शेखरकारैः तस्माद् वक्ष्यमाण इत्यादौ सत्यभिधाने इत्युक्तं यदि शिष्टानां प्रयोगः अस्ति चेत् इति। तेन किं ज्ञायते वक्ष्यमाणशब्दस्य स्त्रियाम् अनभिधानमेव इति सूचितम्। एवं स्थिते यत्तु किङिति च इति सूत्रभाष्ये यासुटो ङिद्वचनस्य न ङिदादेशानां ङित्वम् इत्यर्थे ज्ञापकता उक्ता तत्तु वार्तिकमतं नाम ङिदादेशाः ङितः न भवन्ति इति ज्ञापकत्वम् उक्तं यासुडो ङिद्वचनस्य किन्तु तत्तु वार्तिकमतं कुतः ङिच्चपिन्ना इत्यादेः तेन अनुक्तेः ङिच्चपिन्ना पिच्चङ्गनीति सिद्धान्तः वार्तिकारैः नोक्तः किञ्च यदपि गाङ्लिटि इति सूत्रे गाङो ङित्वं सानुबन्धकादेशे अनुबन्धस्थानिवत्वस्य ज्ञापकत्वमुक्तं वार्तिककृतं। वार्तिकारैः स्थलद्वये एवं प्रदर्शितं कथम् इत्युक्ते यासुटो ङिद्वचनेन ङिदादेशाः ङितो न भवन्ति इत्युक्तं किङित्सूत्रे भाष्ये। एवं गाङ्लिटि इति सूत्रे भाष्ये गाङो ङित्वं सानुबन्धकादेशे अनुबन्धस्थानिवत्वस्य ज्ञापकत्वम् इत्युक्तम् इदमुभयं तदपि प्रयोजनाभावात् इत्यादिना भाष्ये दूषितम्। अतः इदमुभयमपि वार्तिककारैः उक्तं किन्तु प्रयोजनाभावात् इति कथयता भगवता भाष्यकृता इदं तत्र वार्तिकाराणां मतं निराकृतं दूषितम् इति। अत्र प्रश्नः अस्ति किङिति च इति सूत्रे भाष्ये लकारस्य ङित्वादादेशेषु स्थानिवद्भावः अचिनवम् असुनवम् अकरवम् इति आक्षेपः जातः। नाम अत्र अचिनवम् असुनवम् अकरवम् इत्यत्र लङ् लकारः लङ्ः स्थाने उत्तमपुरुषैकवचने मिप् तस्थस्तमोपान्तान्तनामयसूत्रेण अम् आदेशः आगतः। नाम श्नु विकरणः भवति अचिनु अम् सार्वधातुकारसूत्रेण उकारस्य गुणः क्रियते अचिनो अम् अवादेशे अचिनवम् असुनवम् अकरवम् इति। इदानीं लकारस्य ङित्वात् अत्र लकारः अस्ति लङ् तस्य स्थाने मिप्पु तस्य स्थाने अम् आगति हेतोः आदेशेषु स्थानिवद्भावः नाम लङ् स्थाने यः मिप्पु तस्य स्थाने अहं सोऽपि स्थाने ङित् भवति इति हेतुः गुणो न स्यात् इत्याक्षेपः कृतः। तदानीं समाधानोक्तं लकारस्य ङित्वादादेशेषु स्थानिवद्भावप्रसङ्ग इति चेत् यासुडो ङिद्वचनात् सिद्धम् इति। नाम अयं दोषः नास्ति कथं यासुडो ङिद्वचनं यदयं यासुडो ङिद्वचनं शास्ति तज्ज्ञापयत्याचार्यः न ङिदादेशाः ङितो भवन्ति ङितां स्थाने ये आदेशाः ते ङितो न भवन्ति कथं ज्ञाप्यते इत्युक्ते यासुड् परस्मैपदेषु धातु सूत्रे यासुडः ङिद्वचनात् इत्येवं रीत्या भाष्ये पंक्तिः दृश्यते। अत्र यासुटि ङिति कार्याभावेन अचरितार्थमिति समुदायस्यैव तन्ङित्वमिति तस्य तद्विधानं व्यर्थं सत् ज्ञापकं भवति। ङिदादेशाः इत्यत्र छायाकाराः लिखन्ति अतिदिष्ट ङकारेत्काः आदेशाः इत्यर्थः तेन तसाद्यादेशा ङितो भवन्त्येव। एवञ्च अत्र प्रष्टुः आशयः कः इत्युक्ते पिदर्थं ङित्वम् इति भाष्येण अत्र विरोधो अस्ति। पूर्वं पिदर्थं ङित्वम् इत्युक्तं किन्तु अत्र भाष्यात् किं लभ्यते इत्युक्ते न ङिदादेशा ङितो भवन्ति अचिनवम् असुनवम् अकरोमि इत्यत्र यः स्थानिवद्भावेन गुणनिषेधः प्राप्तः तत् कथं तत्र गुणः प्रवर्तते इत्युक्ते ङिदादेशा ङितो न भवन्ति इति भाष्ये उक्तम्। इदानीम् एतद् भाष्यं दीक्षितस्य अनुकूलतया वर्तते किल इति चेत् समाधानोच्यते न ङिदादेशा ङितो भवन्ति इति भाष्यकाराणाम् उक्तिर्न किन्तु वार्तिकाराणाम् उक्तिः। अतः
पिदर्थङ्गित्वम् इत्यनेन न विरोधः। एतावता वार्तिकाराः न इदादेशाङ्गितो भवन्ति इति वदन्ति। भाष्यकाराणां तु सर्वात्मना विरुद्धमिदम्। इदानीं किं मतम् अस्माभिराश्रयणीयम् इत्युक्ते यथोक्तं मुनीनां प्रामाण्यम् इति। एवमेव गाङ्ग्लिटि इति सूत्रे भाष्ये ङित्करणं किमर्थं ज्ञापकं सानुबन्धकस्यादेशवचन इत्कार्याभावस्य एतत् ज्ञापयत्याचार्यः सानुबन्धकस्य आदेशे इत्कार्यं न भवति। सानुबन्धकस्य आदेशे इत्कार्यं न भवति इति ज्ञापयति इति। कुत्र अयं विचारः? गाङ्ग्लिटि इति सूत्रे ङित्करणं किमर्थं गा इत्यादेशः विधीयताम् इति। ज्ञापकं सानुबन्धकादेशवचन इत्कार्याभावस्य एतत् ज्ञापयत्याचार्यः सानुबन्धकस्यादेशे इत्कार्येण भवति इति। इदमपि वचनम् अथवा इमान्यपि वचनानि भाष्यकाराणां न किन्तु वार्तिककारस्यैव। अतएव तस्मान्नार्थो ज्ञापनेन इति भगवता भाष्यकृता उक्तम्। अतः न इदादेशाङ्गितो भवन्ति इति वचनं वा सानुबन्धकस्यादेशे इत्कार्यं न भवति इति वचनं वा न प्रकृतोपयोगी इति सिद्धान्तः। एतावता अयं प्रकटकः समाप्तः। अतः वक्ष्यमाणा इत्यत्र ङीप् वारणार्थं यासुडोङ्गिद्वचनलाश्रयमन्धकारादेशानामिति ज्ञापकत्वम् उक्तं, किन्तु तच्च ज्ञापकत्वं न घटते। यासुडोङ्गिद्वचनस्य सार्थक्यम् अस्त्येव। अतः नागेशोपाध्यायनं सिद्धान्ते वक्ष्यमाण इति शब्दस्य स्त्रीलिङ्गे प्रयोग एव न भवति। यदि क्वचित् अभिधानमस्ति चेत् स्त्रियां प्रयोगः कर्तव्यश्चेत् अजादिपाठात् तत्र टाप् प्रत्ययः कर्तव्यः इत्येतावता अयं प्रकटकः समाप्तः। अनन्तरं प्रश्नः, टिड्ढाणै द्वयसच् इत्यादि सूत्रे ढ टित् ढ इत्यवरिते ढ इति निरनुबन्धकः उच्चारितः। अतः ढ प्रत्ययान्तः निरनुबन्धकः ढ प्रत्ययान्तः यः स्यात् तस्मादेव ङी प्रत्ययः इति भवति। एवं स्थिते ढ प्रत्ययान्ताद् ङी भवति इत्यत्र किम् उदाहरणमुक्तं? सौपर्णेयी इति। नाम सुपर्णा इत्यस्मात् स्त्रीभ्यो ढक् इति सूत्रेण ढक् प्रत्यये कृते सति प्रकृतसूत्रेण ङी प्रत्ययः भवति स्त्रियामिति। किन्तु निरनुबन्धकग्रहणेन सानुबन्धकस्य सूत्रे ढ इति निरनुबन्धकः उक्तः। भवद्भिः उदाहरणं प्रदर्शितं सौपर्णी इति स्त्रीभ्यो ढक् इति, तत्र सानुबन्धकः। अतः निरनुबन्धकग्रहणे सानुबन्धकस्य ग्रहणं नास्ति इत्युक्तत्वात् कथम् अत्र ढक् प्रत्ययान्तस्य उदाहरणत्वेन ग्रहणम् इति प्रश्नः। समाधानम् उच्यते, भवदुक्तं सत्यं, किन्तु ढ प्रत्ययः कुत्रापि अस्ति वा अष्टाध्याय्याम् इति चेत् अस्ति। कुत्र अस्ति? शिलाया ढः इति सूत्रे। एवं ढश्छन्दसि इति सूत्रे निरनुबन्धकः अस्ति, नास्ति शङ्का। किन्तु तस्य स्त्रियाम् आवृत्तेः शिलाया ढः इति सूत्रिणः ढ प्रत्ययः विहितः, सः ढ प्रत्ययः स्त्रियां नास्ति। इदानीं टिड्ढाणे सूत्रेण ङीप् कुत्र भवति? ढान्ताद् ङीप् इत्युक्ते स्त्रियां विद्यमानः। अतः सानुबन्धकस्यैव ढकः अत्र ग्रहणं। कुतः इत्युक्ते शिला इव शैलेयम् इवार्थे शिला शब्दात् ढ प्रत्ययः क्रियते, तेन शीलेयम् इत्यवरीत्य अत्र रूपं भवति। एवं ढश्छन्दसि इति सूत्रनीतः ढ प्रत्ययः सभाशब्दात् विहितः। स च साधूनव सभायां साधुः इत्यस्मिन् अर्थे तत्र सभेयः इति अयमपि योग्यतया पुंसेव भवति। अतः केवलं ढ इति निरनुबन्धकः प्रत्ययः स्थलद्वये वर्तते, शिलाया ढः एवं ढश्छन्दसि। अत्र उभयत्र यद्यपि निरनुबन्धकः अस्ति, किन्तु एकः आद्यस्तु क्लीबे एव भवति। शिलाढ इति सूत्रेण विहितः ढ प्रत्ययान्तः शब्दः क्लीबे एव भवति। ढश्छन्दसि इति सूत्रेण विहितः ढ प्रत्ययः पुंसेव भवति इति हेतोः तयोर्द्वयोरपि स्त्रियां प्रवृत्तिः नास्त्येव। अतः अत्र ढकः एव सानुबन्धकस्य ग्रहणम् इति न कश्चित् दोषः। प्रकृतसूत्रस्थं भाष्यमत्र मानं कथम् इति चेत् ढग्रहणे सानुबन्धकस्य उपसंख्यानं तत्र उपसंख्यानं कर्तव्यं न कर्तव्यं। ढग्रहणे सानुबन्धकस्य उपसंख्यानं कर्तव्यम् इति वार्तिकारे उक्तं। नाम टिड्ढाणे इति सूत्रे ढ इत्यनेन
कदाचित् निरडबन्धकस्य ग्रहणं प्राप्नोति किन्तु सानुबन्धकस्य उपसंख्यानं कर्तव्यम् इति। तदुपरि शङ्का तत्र उपसंख्यानं कर्तव्यं भाष्यकारे उक्तं न कर्तव्यम् अननुबन्धकः ढशब्दः स्त्रियां नास्ति स्पष्टमुक्तं भगवता भाष्यकृता इति सानुबन्धकस्य ग्रहणं न च अयमस्ति शिलाया ढः इति प्रश्नः समाधानं नैष स्त्रियां वर्तते इति भवतु अयं तर्हि ढश्छन्दसि ढः अस्ति एषो विन स्त्रियां वर्तते नाम शिलायां ढ सूत्रेण विहितः ढ प्रत्ययः क्लीबे वर्तते ढश्छन्दसि सूत्रेण विहितः ढ प्रत्ययः पुंसि वर्तते स्त्रियां नास्ति हेतोः अत्र निरडबन्धकस्य ग्रहणं नास्ति किन्तु सानुबन्धकस्यैव ग्रहणं भवति अगतिकगत्या अतः ढग्रहणे सानुबन्धकस्य उपसंख्यानमिति वचनं नावश्यकमेव इति भगवता भाष्यकृता इदं वचनं प्रत्याख्यातम्। अनन्तरम् ऐन्द्री नाम टित् ढ अण् अत्र सास्य देवता इत्यण् नाम इन्द्रः देवता अस्य ऊरुदघ्नि इत्यादि प्रमाणे द्वयसु च दघ्ने मात्र च संख्याय अवयवे तयपु मात्रजति मात्रशब्दादारभ्य ऐचश्चकारेण प्रत्याहार इति उभयी इति सिद्धिः तत्र ऐच् प्रत्ययान्तरम् अतएव उभशब्दस्य जसि सर्वनामत्विकल्पो न इति नवेति विभाषा इत्यत्र भाष्ये स्पष्टम् इति नागेशोपाध्यायनं पङ्क्तयः। अत्र मात्रच् इति प्रमाणे द्वयश्च दघ्ने मात्र च इति सूत्रहित मात्रच् प्रत्ययः एव इति न किन्तु तस्मिन् सूत्रे मात्र इत्यस्मादारभ्य ऐचः चकारेण प्रत्याहारः इत्युच्यते तेन इतरेषामपि अत्र ग्रहणं भवति। ऐन्द्री देवतार्थे अण् नाम इन्द्रः देवता अस्याः इत्यस्मिन् अर्थे पूर्वोक्तया रीत्या इन्द्र अण् आदिवृद्धि ऐन्द्र अ यस्य चकार ऐन्द्र अ ऐन्द्र अण्णन्तत्वात् ङी प्रत्यये कृते ऐन्द्री एवं ऊरुदघ्नि ऊरु प्रमाणं यस्याः सरस्याः सा ऊरुदघ्नि नाम दघ्नच् प्रत्ययः प्रमाणे द्वयश्च दघ्ने मात्रजः दघ्नच् ऊरुदघ्न प्रकृतसूत्रे टिड्ढाणे द्वयश्च दघ्ने मात्र दघ् ङी प्रत्यये कृते सति ऊरुदघ्ने ऊर्द्वयसि ऊरुमात्री इति भवति। एवं प्रमाणे उदाहरणं भवति तदेव प्रमाणे पंचतयी इति टिड्ढाणे द्वयसच दघ्ने मात्रच तयपु यथा न अत्रापि अत्र तयपु प्रत्ययः क्रियते तयप् प्रत्यये कृते संख्याया अवयवे तयपु पंचतय तय प्रत्ययान्तत्वात् ङी प्रत्यये कृते पंचतयी इति प्रमाणे द्वयसच दघ्ने मात्रच इति इदानीं मात्रच इति प्रत्याहारः कथम् इत्युक्ते प्रमाणे द्वयसच दघ्ने मात्रचः इति सूत्रे मात्र इति शब्दादारभ्य द्वित्रिभ्यां तयस्या यज्वा द्वित्रिभ्यां तयस्य अयच् इत्यत्र यः चकारः वर्तते अतः प्रमाणे द्वयसच इत्यादि सूत्रे मात्र इति शब्दादारभ्य ऐचः चकारपर्यन्तं प्रत्याहारः तेन उभयशब्दादपि ङी प्रत्ययो भवति। कथम् उभय इति शब्दे अयच् नाम उभय इत्यत्र यः अय इति श्रूयेत अयच् तयप् स्थानिकः नास्ति किन्तु स्वतन्त्रोऽयम् अयच् प्रत्ययः अतएव जसि प्रथमचर्म तयाल्पार्धगतविनियमाश्च इति सूत्रेण विकल्पः नास्ति यतोहि प्रथम चर्म तय इति वर्तते तया इत्युक्ते साक्षात् तय प्रत्ययान्तः शब्दः यः वर्तते पंचतय इति तस्यैव अत्र ग्रहणं भवति तया इत्यस्य स्थाने यः अयच् विहितः तस्य ग्रहणं नास्ति अतः अयचः विकल्पः तत्र नास्ति किन्तु सर्वादित्वात् नित्यैव सर्वनामसंज्ञा नवेति विभाषा इति सूत्रे भाष्ये अयच् प्रत्ययान्तरम् इत्युक्तम् अतः अयच् इत्युक्ते तय प्रत्ययस्य स्थाने अयज् इति न किन्तु अयं स्वतन्त्रः प्रत्ययः इति भाष्येऽप्युक्तम्। अनन्तरम् अत्र नवेति विभाषा इति सूत्रस्थं भाष्यं किञ्चिदिव परिशीलयामः प्रसङ्गात्। उभयशब्दः सर्वादिषु पठ्यते तयपः अयचादेशः क्रियते तेन वा नित्ये प्राप्ते अन्यत्र वा अप्राप्ते उभयत्र वा इति अप्राप्ते इति नाम प्रथमचर्मतयाल्पार्धगतविनियमाश्च इति सूत्रेण जसि परे या सर्वनामसंज्ञा उक्ता तत्र विकल्पेन किं प्राप्तविभाषा वा अप्राप्तविभाषा वा उभयत्र विभाषा वा इति चेत् अप्राप्तविभाषा
कथम् इति चेत् अयच् प्रत्ययान्तरं यदि प्रत्ययान्तरम् उभयी इति ईकारो न प्राप्नोति भोः अयच् स्वतन्त्रः प्रत्ययः इत्युच्यते चेत् ङी प्रत्ययः केन सूत्रेण हितः टिड्ढाण इति सूत्रेण तत्र टित् ढ अण् ऐ द्वयसच दघ्नच मात्रच तयपु टक्कु टञ् कै क्वरप् एते प्रत्ययाः सन्ति तत्र अयच् इति तु नास्ति यदा नास्ति उभय इति अयच् प्रत्ययः स्वतन्त्रः वर्तते इति चेत् तत्र ईकारो न प्राप्नोति तर्हि ङीप् कथम् इति चेत् मा भूदेवं भोः उभय इति शब्दस्य अस्मिन् सूत्रे पाठः मास्तु नाम अथापि सिद्ध्यत्येव ङीप् कथमित्युक्ते मातृचः इत्येवं भविष्यति सूत्रे टिड्ढाणै द्वयसच् दघ्ने मात्रच इत्यस्ति किल अतः अत्र मात्रच वर्तते भोः मात्रच इति कथं वर्तते इति चेत् मात्रचित् नेदं प्रत्ययग्रहणं प्रत्ययस्य ग्रहणं नास्ति किं तर्हि प्रत्याहारग्रहणं मात्रचित् प्रत्याहारः क्वसन्निविष्टानां प्रत्याहारः नाम कुत्रत्यानां प्रत्ययानाम् अयं प्रत्याहारः इत्युक्ते मात्रशब्दात् प्रभृति आ ऐचश्चकारात् पूर्वमुक्तं बहुवारं नाम प्रमाणे द्वयसुदघ्ने मात्र इति सूत्रे मात्र इति शब्दादारभ्य नित्यभ्यान्तयस्य आयज्वा इत्यत्र यः अयज् वर्तते तावत्पर्यन्तं प्रत्याहारः तस्मिन् प्रत्याहार अयच् इत्यपि वर्तते अतः अयच् प्रत्ययान्तत्वेन नाम अयच् इति प्रत्ययः इत्युक्ते मात्रचि अन्तर्भूत इति हेतोः मात्रचन्तत्वात् अत्र ङी प्रत्ययः सिद्ध्यति इति भाष्यकाराणाम् आशयः अनन्तरम् आक्षिकी इत्यत्र प्रक्रिया विचारिता यथा आक्षिकी इति तेन दीव्यति खनति जयति जितम् इति सूत्रेण ठक् प्रत्ययः भवति नाम अक्षैः दीव्यति इत्यस्मिन् अर्थे दीव्यति नाम क्रीडति इत्यस्मिन् अर्थे अक्षशब्दात् ठक् तस्य एक इकादेशः आदिवृद्धि आक्षा इका यस्य चकारलोप आक्षिक प्रकृतसूत्रेण तत्र ठगन्तत्वात् ङी प्रत्यये कृते आक्षिकी तदस्य पण्यम् इत्यधिकारे लवणाठञ् एतावत् आक्षिकी इति जातम् अनन्तरं लावणिकी नाम लवणं पण्यम् अस्याः इत्यस्मिन् अर्थे लवणाठञ् लवणाठञ् आदिवृद्धि लवणठ ठस्य एकादेशे लावणिका ठयन्तत्वात् ङीपि लावणिकी अनन्तरं यादृशी इति वर्तते यादृश्यां नाम यादृशी इति शब्दे त्यदादिशदृशोनालोचने कैञ्च इति सूत्रेण यद् इत्युपदपूर्वकात् दृशधातोः कै प्रत्यये कृते यद् दृश अ इदानीम् आ सर्वनामः इति सूत्रेण यद् इत्यत्र तकारस्य स्थाने आकारादेशस्य कृते यादृश अ यादृश कै प्रत्यान्तयं शब्दः हेतोः टिड्ढाणै द्वयसच् दघ्नै मात्रच तयपुठकुटै कै कयन्तत्वात् ङीपि यादृशी इति भवति अनन्तरं क्वरप् इत्वरि इत्युदाहरणम् अत्र इण् गत इत्यस्मात् धातोः इण् नश जि सर्तिभ्यः क्वरप् इति सूत्रेण क्वरप् प्रत्ययः क्रियते तेन इण् नाम नकारसर्मन्धलोपे क्वरप् इत्यत्र ककारपकार णमन्धलोपे इ वर ह्रस्वस्य पिति कृते तु क्वरप् पिदस्ति इति हेतोः तुगागमे सति इत्वर क्वरप् प्रत्ययान्तत्वात् ङी प्रत्यये कृते तत्र इत्वरि इति भवति इदानीं क्वरप् इत्यत्र वरप् इति वा उच्यतां नो चेत् क्वर इति वा उच्यताम् अनुबन्धद्वयं किमर्थम् अनुबन्धद्वयोपादान स्पष्टार्थं वस्तुतः आवश्यकता नास्ति कुतः इत्युक्ते स्थेशभासपिसकसो वरच् इति सूत्रं तेन सूत्रेण यः वरच् प्रत्ययः वितः तस्य व्यावृत्त्यर्थम् अत्र क्वरप् इति उच्यते चेत् तर्हि क्वर इत्युच्यतां वरच् अन्यः क्वर अन्यः ग्रहणं न भवति अथवा वरप् इत्युच्यतां तेनापि वरचः व्यावृत्तिः सम्भवति इति हेतोः अनुबन्धद्वयोपादानं किमर्थम् इति चेत् स्पष्टार्थं नाम अनावश्यकः इत्येव अर्थः कुतः इत्युक्ते वरज् व्यावृत्तेः वरच् प्रत्ययस्य व्यावृत्तेः अन्यतरेणापि सिद्धेः नाम क्वर इति केवलं ककारानुबन्धस्य उच्चारणे वा नो चेत् तत् त्यक्त्वा वरप् इति पकारानुबन्धस्य उच्चारणे एव तत्र वरच् प्रत्ययस्य वारणं कर्तुं शक्यते इति हेतोः अनुबन्धद्वयोपादानं स्पष्टार्थं नाम अनावश्यकम् इत्येव एवं स्थिते परिभाषाम् आश्रित्य वार्तिकञ्च आश्रित्य अत्र ङी प्रत्ययः साधितः यथा ताच्छीलकेणे अण्कृतानि भवन्ति इति परिभाषा अत्र छत्रादिभ्यो णः इति सूत्रेण चुरा शीलम्
अस्याः इत्यस्मिन् अर्थे चोरा इत्यस्मात् प्रातिपदिकात् छत्रादिभ्यो णः इति सूत्रे न प्रत्यये चोरा अ तद्धितेष्वच सूत्रेण आदौर्धौ चौरा अ यस्य इति च आकारलोपे चौर अ चौरा इति वर्तते। इदानीं वस्तुतः न इति प्रत्ययः टिड्ढा इति सूत्रे नास्ति, किन्तु ताच्छीलिके णे नाम तच्छीलार्थे विहितः न प्रत्ययः यः वर्तते तस्मिन् न प्रत्यये अण् कृतानि भवन्ति। नाम अण् प्रत्यय निमित्तकानि यानि यानि कार्याणि उक्तानि तानि प्रवर्तन्ते इत्युक्तत्वात् अत्र अण् प्रत्यय निमित्तकः ङी प्रत्ययः न प्रत्ययान्ते भवति चौरीति रूपं सिद्ध्यति इति परिभाषायाः विषये उदाहरणम्। अनन्तरं वार्तिकं भवति नै स्नैक क्युन् स्तरण तरणानौपसङ्ख्यानं। नाम नै प्रत्ययान्तः स्नै प्रत्ययान्तः ईकक् प्रत्ययान्तः क्षुन् प्रत्ययान्तः ये चत्वारः शब्दाः। एवं तरुण इति शब्दः तरुण इति शब्दस्य एतेभ्यः अपि ङी प्रत्ययः भवति। यथा स्त्रीणां समूहः एवं पुंसां समूहः इत्यर्थे स्त्री शब्दात् पुंस् शब्दात् च स्त्रीपुंसाभ्यां नैस्नयो भवनात् क्रमेण स्त्री शब्दात् नै प्रत्ययः। अत्र नै इत्युक्ते नै तत्पुरुषसम्बद्धः नै नास्ति। यथा न धर्मः धर्मः न सत्यम् असत्यं तादृशः नै नाम निषेधार्थकः यत्र नास्ति, किन्तु अत्र नै नाम प्रत्ययः। एतावत् समूहार्थयं प्रत्ययः विहितः। तथा च स्त्री न आदिवृत्ति स्त्री न अट्कुप् सूत्रेण त्वं नाम नयं तत्त्वात् अत्र अनेन वार्तिकेन ङी प्रत्यये कृते स्त्रीणि। एवं पुंसां समूहे इत्यर्थे पुंस् इत्यस्मात् प्रातिपदिकात् स्नै प्रत्यये आदिवृतौ पौंस्न अयमपि तत्र स्नै प्रत्ययान्तः अस्ति इति हेतोः अनेन वार्तिकेन ङी प्रत्ययः क्रियते, तेन पौंस्नि। अनन्तरं नै स्नै ईकक् शक्ति प्रहरणम् अस्याः इत्यस्मिन् अर्थे प्रहरणं नाम आयुधम् इत्यर्थः। नाम शक्तिनामकम् आयुधं यस्याः वर्तते तस्मिन् अर्थे शक्तियष्ट्योरीकक् इति सूत्रेण शक्ति इत्यस्मात् ईकक् इति प्रत्ययः शक्ति ईकक् ककार सर्वमन्धलोपे किति च आदिवृद्धौ शाक्ति ईक यस्य इति च इकारलोपे शाक्ति ईक शाक्ति ईक अयं प्रत्ययः ईकक् प्रत्ययान्तः वर्तते। अतः ङीपि शाक्तिक ई यस्य इति च अकारलोपे शाक्तिकी इति। अनन्तरं क्षुन् अनाढ्यः आढ्यः क्रियते अनेन इत्यस्मिन् अर्थे आढ्य इत्युवद पूर्वक क्री धातोः आढ्य सुभग स्थूल इत्यादिना सूत्रेण क्षुन् प्रत्यये कृते तत्र ककारणकरणमन्दलोपे यु नाम आढ्य कृ यु योवर्णको अनादेशः आढ्य कृ अन सार्वधातुकार सूत्रेण क्री धातोः ऋकारस्य गुणे रपरत्वे च आढ्य कर अन नत्वे आढ्य कर्ण। इदानीं अरुर्द्विषदजन्दस्य मुम् इति सूत्रेण खिदन्ते उत्तरपदे परे मुम् आगमः क्रियते आढ्यं कर्ण। इदानीं मौनस्वारे सूत्रेण अनुस्वारे अनुस्वारस्य परस्वरण सूत्रेण परसवर्णे च आढ्यं कर्ण। अयं शब्दः क्षुन् प्रत्ययान्तः अस्ति। अतः अनेन वार्तिकेन ङी प्रत्यये कृते आढ्यं कर्ण ई यस्य चकारलोपे आढ्यं करणी इति नै प्रत्ययान्तस्य स्नै प्रत्ययान्तस्य ईकक् प्रत्ययान्तस्य क्षुन् प्रत्ययान्तस्य उदाहरणानि सम्पन्नानि। अनन्तरं स्वतन्त्रौ द्वौ शब्दौ तरुण इति शब्दात् तरुण इति शब्दात् च अनेन ङि विधीयते तरुणी तरुणी इति। वस्तुतः तरुणशब्दात् तरुणशब्दात् च वयस्य चर्म इति वाच्यम् इति वार्तिकेन ङि प्रत्ययः वक्तुं शक्यते। यथा वधूटी चरण्टी इत्यत्र ङि उक्तः तद्री तत्र वक्तुं शक्यते, किन्तु गौरादिपाठात् ङि षु प्रत्ययः प्राप्तः। यद्यपि वयस्य चरवाच्यमिति वार्तिकेन ङी प्रत्ययः प्राप्नोति, किमु द्वौ शब्दौ तत्र गौरादिगणे पठितुमिति हेतोः ङीष् प्रत्यये प्राप्ते तदपवादतया अत्र पुनः ङीपः एव विधानार्थम् अस्मिन् वार्तिके तयोर्द्वयोर्ग्रहणम्। एतावता ताच्छीलकेण कृतानि भवन्ति इति परिभाषायाः उदाहरणम्। एवं तत्र नैस्नैक्यं स्तरणतरणानुपसङ्ख्यानुवार्तिकस्य उदाहरणानि च विमृष्टानि। पाठस्य एवं रीत्या सारः अस्ति। यासुट् परस्मैपदेषु उदात्तो ङिच्चा इति सूत्रे यासुरो ङिद्वचनलाश्रयमनुबन्धकारणआदेशानाम् इति दीक्षितैः यत् ज्ञापकत्वमुक्तं तज्ज्ञापकत्वं नागेशोपाध्यायैः भाष्यप्रामाण्येन निराकृतम्। पिच्चङिन्ना ङिच्चपिन्ना इति सिद्धान्ते भाष्यद्वयप्रामाण्यमुक्तम्। किञ्च निरडबन्धकग्रहेण नसानबन्धकस्य परिभाषायाः प्रस्तावना कृता ढ विषये, किन्तु
सा परिभाषा अत्र न प्रवर्तते। कुत्र कुतः इत्युक्ते कुत्रापि निरडबन्धकस्य ढ इति प्रत्ययस्य नाम स्त्रियाम् अवर्तनात् इति समाधानम् उक्तम्। एवं स्थिते टिड्ढाणि द्वयस्य दग्धने मातृच् इत्यत्र मातृच् नायं प्रत्ययः किन्तु प्रत्याहारः अतएव उभयी इति रूपं सिद्ध्यति इत्युक्तम्। तदनन्तरम् आक्षिकी इत्यादौ प्रक्रिया प्रदर्शिता। ततः ताच्छीलकेन अनुकृतानि भवन्ति इति परिभाषया चौरी इति रूपसाधनम्। एवं नैस्तैकिकस्तरणतरणानुपसङ्ख्यानम् इति वार्तिकेन तत्र स्त्रैणी पौंस्नी इत्यादीनो रूपाणां साधनम् इत्येवं रीत्या अस्मिन् पाठे एते अंशाः विस्तरेण विचारिताः इति शम्।